नमो वन्याय च कक्षाय च नमः शवाय च प्रतिशवाय च नमः सुखेनाय च सुरथाय शौराय च भवेदिने च नमो बिल्विने च कवचिने च नमो वर्म्यणे च करोधिने च नमः सुताय च शतसेनाय च नमो दुन्दुव्याय च अनन्याय च नमो दक्षिणे च प्रभुषाय च नमो निगङ्गिणे कृष्णेशवे च युधिने च नमः स्वायुधाय च सदन्वने च नमः श्रुत्याय च वध्याय च नमः काट्याय च नीव्याय च नमः कुल्याय च नरस्याय च नमो नादेयाय गोप्याय च वड्याय च नमो विप्रियाय च लभ्याय च नमो मेघ्याय च विरुद्ध्याय च नमो वर्ग्याय च नमो वात्याय च रेग्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च गुणाय च नमः संगवे च वसवते च नमः भीमाय च नमो ग्रेवदाय च दूरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृषेभ्यो नमस्ताराय नमः संभवाय च मयो भवाय च नमः शङ्कराय च मस्कराय च नमः शिवाय च शिवतराय च नमः पाद्याय च वाद्याय च प्रचरणाय चोत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः सख्याय च भेन्याय च नमः सुगत्याय च प्रभाव्याय च विमुक्तिलाय च श्रवणाय च नमः कवर्दिने च बुलतये च नमो हिरण्याय च प्रपद्याय च नमो वृद्ध्याय च गोष्ठाय च नमः तल्भ्याय च हृदयाय च निवेक्ष्याय च नमः काट्याय च कवरेक्याय च नमः सुस्याय च हरित्याय च नमः पागुंसव्याय च रजस्याय गोप्याय च लभ्याय च नमः ऊर्व्याय च सौर्व्याय च नमः वर्णाय च वर्णसदाय च नमः कुमाराय च विघ्नते च नमः आकितते च प्रकितते च नमः कृतभो धनकृतवत्सवो नमो गिरिकेभ्यो देवानागर्देभ्यो नमो विष्णुकेभ्यो